नमस्ते शुभसन्ध्या मित्राणि। तो विगतदिने वयं भाषाशिक्षणकौशलानां प्रथमकौशलम् इत्युक्ते श्रवणकौशलसम्पर्के विस्तृतरूपेण चर्चां कृतवन्तः। पुनश्च ये केऽपि प्रश्नाः आसन् तान् प्रश्नानपि वयं तत्र सम्यक् रूपेण आलोचितवन्तः। अद्य वयं द्वितीयसत्रे भाषाशिक्षणस्य द्वितीयं कौशलं भवति भाषणकौशलं। भाषणकौशलस्य सम्पर्के विस्तृतरूपेण चर्चां कुर्मः। पुनश्च तत्सम्पर्के ये केऽपि प्रश्नाः सन्ति तान् प्रश्नानपि वयम् अत्र एव अद्य आलोचनां कुर्मः एव। अनन्तरं परस्मिन् समये पठनकौशलसम्पर्के अथवा लेखनकौशलसम्पर्के एव चर्चां कुर्मः एव। तर्हि अचिरात् एव आरम्भं कुर्मः। भाषणकौशलसम्पर्के किं नाम भाषणमस्ति, भाषणस्य भाषणकौशलस्य कानि कानि अङ्गानि सन्ति, भाषणकौशलविकासार्थं वयं किं कर्तुं शक्नुमः, एतेषु सर्वेषु विषयेषु वयं तत्र चर्चां कुर्मः एव। यदि भवन्तः अत्र नूतनः सन्ति भवन्तः अत्र इन्स्टाग्राम् मध्ये एव अनुकरणं कर्तुम् अर्हन्ति। अत्र अहं संस्कृतनियुक्तिसम्पर्के सूचनाः प्रेषयामि। PDF इत्यादिकं प्राप्तुं भवन्तः टेलिग्राम् मध्ये प्रविष्टुम् अर्हन्ति एव। तर्हि आरम्भं कुर्मः। किं वदति अत्र, यदि एकं बालं वयं पश्यामः, बालम् एकः लघुबालकः 45 इत्युक्ते 45% किं करोति, प्रतिदिनं सः केवलं शृणोति। एतत् प्रारम्भिककार्यम् अस्ति। अतः श्रवणकौशलस्य विकासार्थं वयं किं किं कर्तुं शक्नुमः, तत्र कानि कानि साधनानि सन्ति, तेषु विषयेषु प्रथम वीडियो मध्ये चर्चा सञ्जाता एव। द्वितीयं कस्ति, तस्य किमेव वदन्ति इत्युक्ते भाषणकौशलं। भाषणकौशलस्य 35% तस्य किं भवति, भाषणकौशलम् अस्ति। भाषणकौशलस्य विकासार्थं वयं किं कर्तुं शक्नुमः, तत्र कानि कानि सोपानानि सन्ति, तत्र के उपायाः सन्ति, एतेषु विषयेषु अद्य अत्र चर्चां कुर्मः एव। एतत् एकवारं ग्राफ् पश्यन्तु। ध्वनियुक्तं के भवन्ति, अस्माकं श्रवणकौशलं भवति ध्वनियुक्तं, पुनश्च भाषणं भवति अस्माकं ध्वनियुक्तम्। इत्युक्ते एतद्वयं श्रवणं पुनश्च भाषणं, श्रवणम् अनन्तरं भाषणम्, एतद्वयं किं भवति, सर्वदा अस्माकं ध्वनिः सह सम्पर्कितः भवति। किन्तु लिपियुक्तं के भवन्ति इत्युक्ते पठनं लेखनम्, एतद्वयं लिपि सह सम्बन्धितः भवति एव। किन्तु यदि वयं विषयं ग्रहीतुम् इच्छामः, तदर्थं कः उपायः अस्ति इत्युक्ते विषयग्रहणार्थम् इत्युक्ते श्रवणम् एकः उपागमः अस्ति, अन्य एकः उपागमः भवति एव पठनम् इति। विषये यदि वयं विषये यदि वक्तुम् इच्छामः, अभिव्यक्तिनिमित्तं भाषणं भवति, लेखनं भवति। अग्रे पश्यामः। सम्प्रति भाषणकौशलं नाम किं, भाषणकौशलस्य सम्पर्के सामान्यरूपेण एकवारम् अवगच्छामः, अनन्तरम् अग्रे पुनश्च वयं पश्यामः एव। किं वदति भाषणकौशलसम्पर्के, भाष्यते अनया इति भाषा। प्रारम्भिकसमये भाषणम् इति शब्दस्य अर्थं पश्यन्तु। किं वदति, भाषणम् इत्युक्ते भाष्यते अनया इति भाषा। अत्र भाषा इति प्रारम्भिकसमये शब्दः अस्ति, भाषणम् इति पूर्वं भाषा इति शब्दः अस्ति, भाषा इति अस्ति। भाष्यते अनया इति भाषा, कदाचित् प्रश्नः आगच्छति एव। भाषणकौशलं किं भवति, भाषाशिक्षणस्य द्वितीयं सोपानम् अस्ति। अस्माकं भाषाशिक्षणस्य द्वितीयं सोपानं किं भवति, भाषणकौशलं भवति। प्रथमं कौशलं भवति श्रवणकौशलं, द्वितीयं कौशलं भवति अस्माकं भाषणकौशलमेव। द्वितीयं भवति भाषणम् एका कला भवति। यथा अस्माकं 64 कलाः सन्ति किल, तेषु 64 कलासु भाषणमपि एका का अस्ति, कला अस्ति। सर्वेषां सविधे सा कला न भवति एव। यथा कश्चन भाष्यकारः यथा वदति, यथा भवन्तः कॉमेडी इति भवतः दूरदर्शने कॉमेडी विषये बहवः नाम तत्र सीरियल्स् इत्यादिकम् आगच्छति एव। किन्तु तेषु कॉमेडियन् हास्यकारेषु कः एकः एव भवतः प्रियः भवति, इत्युक्ते यः सम्यक् रूपेण उपस्थापनं करोति तस्य भाषणमेव अस्मभ्यं रोचते, अन्येषां न रोचते। अतः भाषणम् एका का अस्ति, कला भवति एव। अनेन भाषणकलाद्वारा वक्ता क्रमबद्धतया सुसमृद्धतया च स्वविचारान् प्रकटयितुं क्षमः भवति। तेन कलाद्वारा किं भवति, यस्य सविधे एषा कला भाषणकला भवति, सः किं करोति, किमर्थं, यथा पश्यन्तु उदाहरणद्वयं स्थापयामि। नरेन्द्रमोदी महोदय यदा भाषणं वदति तस्मिन् समये किं भवति, तस्य भाषणं बहु रोचते छात्रेभ्यः, सर्वेभ्यः रोचते। इदानीं किञ्चित् जनाः भाषणं श्रोतुं न इच्छन्ति, किन्तु प्रारम्भिकसमये तस्य भाषणं सर्वेभ्यः एव किम् आसीत्, नाम आदररूपेण ग्रहणयुक्तः आसीत्। तस्य कारणं किम् आसीत्, सः क्रमबद्धतया विषयान् उपस्थापयति, समृद्धतया सम्बन्धं संस्थाप्य जनैः सह विषयस्य सम्पर्कं संस्थाप्य बोधयत्, नाम वदन् आसीत्। यथा उत्कलं प्रति आगच्छति ओडिशाप्रदेशं यदि मोदी महोदयः, तत्र सः किं वदति, जय जगन्नाथ इति बिन्दुम् आधारीकृत्य वदति। यदि पश्चिम ओडिशां प्रति गच्छति तत्र जय समलेश्वरी वदति। कथनस्य अभिप्रायः अस्ति, सम्बन्धः सम्यक् रूपेण स्थापयति, जनसम्बन्धः सम्यक् रूपेण संस्थाप्य वदति।
स्वविचारान् प्रकटयितुं क्षमा भवति। परवर्तिसमये वदति किं, स्वविचारान्, तस्य मनसि यद् विचारः अस्ति तं विचारम् अपि सम्यक् रूपेण प्रकटयितुमपि क्षमा भवति। यदि क्रमबद्धरूपेण वदामः, सम्बन्धं संस्थाप्य वदामः, स्वविचारान् यदि सम्यक् रूपेण उपस्थापयामः तर्हि किं भवति, अस्माकं भाषणम् उत्तमरूपेण ग्रहणयोग्यं भवति। यदि छात्रस्य भाषणकलायाः विकासं कर्तुं वयम् इच्छामः तर्हि किं करणीयं, बाल्यात् एव अभ्यासं यदि छात्राणां कुर्मः भाषणक्षेत्रे तर्हि तेषां किं मौखिकरूपं परिमार्जितं भवति। सर्वे जनाः, भवन्तः पश्यन्तु, विद्यालये शिक्षकाः सन्ति, ते विद्यालये पाठयितुं सक्षमाः भवन्ति किन्तु भाषणं दातुं सक्षमाः न भवन्ति। किन्तु तादृशाः ये खलु नेतारः सन्ति ते कदाचित् पाठने तथा क्षमाः न सन्ति किन्तु भाषणे मूर्धन्ये सन्ति। तस्य कारणं किं, बाल्यात् एव ते किं कुर्वन्ति, भाषणं कुर्वन्ति, भाषाम् अधिकाधिकं वदन्ति, भाषणस्य अभ्यासं कुर्वन्ति। तेन कारणेन किं भवति, उत्तमरूपेण वक्तारूपेण समाजे स्वस्य परिचयं स्थापयन्ति। वक्तुम् अर्हामः, बाल्यात् एव अभ्यासद्वारा किं कर्तुं शक्नुमः, मौखिकरूपं परिमार्जितं कर्तुं वयं शक्नुमः एव। वर्णात्मकशब्दानां भावानाम् अभिव्यक्तिः एव भवति मौखिकं। मौखिकम् इत्युक्ते किं भवति, वर्णात्मकशब्दानां मौखिक अभिव्यक्तिः एव किं भवति, भाषणम् इति भवति एव, अथवा मौखिकम् एव भवति वर्णरूपेण। यथा उदाहरणमेकम् अत्र स्थापयामि, अन्तिमपङ्क्तिमेव बोधयामि। वर्णात्मकशब्दानां भावनाम् अभिव्यक्ति, क इति शब्दमस्ति, क इति रूपं किं भवति, कटकम् इति भवन्तः अत्र स्थापयन्ति, कटकं। वर्णरूपेण एतत् किम् अस्ति, लिखितमस्ति। वर्णरूपेण लिखितानां शब्दानां भावनानाम् अभिव्यक्तिः एव किम् उच्यते, मौखिकम् इति उच्यते। अत्र लिखितरूपं न भवति, वर्णरूपेण भावानाम् अभिव्यक्तिः मौखिकं भवति। किञ्चित् एव एतत् पश्यन्तु, नाम भाषणस्य एव क्रमविषये, भाषणस्य उत्पत्तिः कथं भवति अथवा भाषायाः उत्पत्तिः कुतः, भाषा इत्युक्ते अस्माकं हृदयात् भाषा कुतः आगच्छति तदेव अस्ति। मुखनिःसृतवाणी एव भाषणं भवति। प्रसिद्धं वाक्यमपि भवति, मुखं भाषणं विद्याप्रमाणम् इति चाणक्यस्य उक्तिः अस्ति। मुखनिःसृतवाणी किं भवति, भाषणम् अथवा कथनं भवति। अस्माकं मुखतः या वाणी गच्छति सा वाणी एव किम् उच्यते, भाषणम् अथवा कथनम् इति उच्यते। यदहं वदामि तत् किम् अस्ति, नाम भाषणम् इति अस्ति। अस्माकं वाणी किम् अस्ति, चतुर्धा भवति। अस्माकं वाणी किं भवति, चतुर्धा भवति। एका अस्ति परा, पश्यन्ति, वैखरी, मध्यमा। बहुवारं पृच्छति प्रश्नः पराविषये पुनश्च वैखरीविषये। अतः सम्यक् रूपेण एतत् सत्रमपि एतान् बिन्दवः, एतेषु बिन्दुषु विषये अपि चर्चां कुर्मः एव। परा इति किम् अस्ति, वाणेः प्रथमरूपं भवति एव परावाणी। एतद् वाणी अपि किं भवति, ब्रह्मस्वरूपा इति भवति। इत्युक्ते साक्षात् यथा वयं मन्दिरं प्रति गच्छामः, उदाहरणमेकं वदामि, तत्र एव परावाणेः अधिकाधिकः प्रयोगः भवति। अस्माकं याः समस्याः सन्ति ताः समस्याः किं वयं देवानां पुरतः एव मुखम् उद्घाट्य वदामः वा न, तत्र किं कुर्मः एव वदामः, वयम् एव मुखम् एव मनसि एव वदामः, मम एषा समस्या अस्ति, समस्या समाधानं करोतु, अथवा या कापि समस्या अस्ति तस्य समाधानं करोतु इत्यादि विषये वदामः। कथं कीदृशं तत्र वाणी भवति, मनसि हृदयात् एव अस्माकं वाणी गच्छति। अतः अत्र वक्तुं शक्नुमः, परवाणी किं भवति, प्रथमरूपं भवति। अस्माकं हृदयात् यत् भावप्रकटनं भवति तद् वयं मुखद्वारा न प्रकाशनं कुर्मः, तथापि तां भावनां वयम् अग्रे सम्प्रसारयामः, तदेव उच्यते किं, परावाणी इति। परवर्तिसमये अस्ति पश्यन्ति। पश्यन्ति किम् अस्ति, प्रकाशरूपा। प्रकाशं करोति किन्तु कुत्र करोति, नाम हृदयात् आनीय कण्ठपर्यन्तम् आनयति। अतः सा भवति किं, द्वितीया भवति पश्यन्ति इति। परवर्तिसमये अस्ति मध्यमकार्यं किं करोति, हृदयतः कण्ठपर्यन्तम् आनयति। तदेव कार्यं कस्य अस्ति, मध्यम इत्युक्ते मध्यमस्तरे कार्यं करोति। अन्ते अस्ति वैखरी। वैखरी इत्युक्ते मुखनिःसृतवाणी। अस्माकं मुखतः या वाणी आगच्छति, यदि अहं वदामि तद् भवन्तः शृण्वन्ति, सा वाणी भवति वैखरी इति। भवन्तः यदा वदन्ति तदेव यदा वक्तारः नाम श्रोतारः यदा शृण्वन्ति तदेव किं भवति, वैखरीवाणी इति। इत्युक्ते अस्माकं प्रकटीभूता या भवति सा एव भवति, प्रकटरूपा भवति एव वैखरीवाणी इति। एतद् ज्ञातवन्तः एव, परा, पश्यन्ति, वैखरी, मध्यम, एतेषु विषयेषु भवन्तः सम्यक् रूपेण ज्ञातवन्तः इति चिन्तयामि। वाणी कतिधा इति प्रश्नः आसीत् एव 2021 प्रथमसत्रे यत् परीक्षा आसीत्, या परीक्षा, तस्यां परीक्षायां प्रश्नः आसीत् एव, वाणी कतिधा इति। अतः वक्तुं शक्नुमः एव, वाणी चतुर्धा भवति, परा, पश्यन्ति, वैखरी, मध्यमा, प्रकटीभूता भवति अथवा प्रकटरूपा भवति अस्माकं वैखरीवाणी इति। परवर्ती विषये पश्यन्तु, भाषणस्य अथवा भाषणकौशलस्य विकासार्थं किं किं भवति। भाषणकौशलस्य विकासार्थं वयम् उच्चारणशिक्षणं प्रारम्भिकसमये छात्रान् दातुं शक्नुमः। परवर्तिसमये सम्भाषणम्, अनन्तरं भाषणदक्षता। इत्युक्ते भाषणं त्रिविधं भवति। प्रारम्भिकसमये उच्चारणशिक्षणं दातव्यं,
परवर्तिसमये सम्भाषणं, तृतीये भवति भाषणदक्षता। उच्चारणमध्ये किं किं द्रष्टव्यं तदेकवारं पश्यामः, परवर्तिसमये अग्रे अपि पश्यामः। उच्चारणमध्ये सः वदति प्रारम्भिकसमये किम् अस्ति नाम ह्रस्व दीर्घ प्लुतवर्णानाम् उच्चारणं। ये वर्णाः ह्रस्ववर्णाः सन्ति तेषां विषये ज्ञानं छात्राणां भवेत्, ये दीर्घवर्णाः सन्ति तेषां विषये अपि छात्राणां ज्ञानं भवेत्, अनन्तरं प्लुतवर्णाः ये सन्ति तेषां विषये अपि छात्राणां ज्ञानं यथा भवेत् तेषु क्षेत्रेषु अस्माकं सर्वदा ध्यानं भवेत्। अतः अ इति वर्णस्य उच्चारणं ह्रस्व अस्ति, अतः ह्रस्वरूपेण कथं वक्तव्यं, किन्तु दीर्घ इति अस्ति एतस्य वर्णस्य उच्चारणं दीर्घी भवति। अतः ह्रस्व दीर्घ प्लुतवर्णानाम् उच्चारणं प्रारम्भिकसमये नाम किं ज्ञानं दातव्यम्। अल्पप्राण महाप्राणवर्णयोः प्रभेदः अपि दर्शनीयः। बहवः अपि न अवगच्छन्ति अल्पप्राणवर्णः कः अस्ति, महाप्राणवर्णः कः अस्ति, एतेषु विषयेषु अपि तेषां ज्ञानं न भवति। अतः एतस्मिन् विषये अपि ज्ञानं दातव्यं। वर्णानाम् इत्युक्ते वर्णप्रकरण इति सम्पर्के अहम् एकं स्वतन्त्र वीडियो विनिर्मितवान्, तद् भवन्तः ऐ बटन् तः प्राप्तुम् अर्हन्ति, अथवा प्लेलिस्ट् मध्ये वर्णप्रकरणम् इति एकं स्वतन्त्रं सत्रम् अस्ति, ततः भवन्तः तत् सत्रं द्रष्टुम् अर्हन्ति एव। सा इत्युक्ते तालव्यस, दन्त्यस, मूर्धन्यस, एते त्रयाणां सानां कथम् उच्चारणं भवति, कथं प्रयोगः भवति, तदपि अस्माकं ज्ञानं छात्रेभ्यः दातव्यमेव उच्चारणक्षेत्रे। अनन्तरं वदति स्वरवर्णानां व्यञ्जनवर्णानां स्पष्टतया भाषणं। स्वरवर्णस्य कथम् उच्चारणं भवति, व्यञ्जनवर्णस्य कथम् उच्चारणं भवति, एतस्मिन् विषये अपि किं स्पष्टरूपेण भाषणं करणीयम्। अनेन छात्रः अपि किं करोति, अनुकरणं कृत्वा एव भाषणक्षमतायाः वृद्धिः भवति, एतदपि स्मरणे स्थापयन्तु। यदि शिक्षकः अत्र तालव्यसकार, दन्त्यसकार, मूर्धन्यसकार एतयोः यदि सम्यक् रूपेण व्यवहारं न करोति, छात्रः अपि तथैव करोति। अतः अत्र शिक्षकस्य एव अधिकं दायित्वं भवति। भाषणक्षेत्रे शिक्षकस्य एव प्रमुखगुरुदायित्वं स्वीकरोति, एतत् स्मरणे स्थापयन्तु। अत्र न कोऽपि अन्य कस्य एव दायित्वं भवति। भाषणशिक्षादानक्षेत्रे शिक्षकस्य प्रमुखदायित्वं भवति। अतः शिक्षकस्वरवर्णानां व्यञ्जनवर्णानां स्पष्टतया उच्चारणं, येन छात्रस्य ज्ञानं भविष्यति। अल्पप्राण महाप्राणयोः प्रभेदं प्रदर्श्य भाषणम्। अल्पप्राणवर्णः कीदृशः भवति, महाप्राणवर्णः कीदृशम् अस्ति, एतयोः मध्ये अपि प्रभेदः दर्शनीयः। गद्यपद्योः गत्यानुगुणं भाषणं, यथा गद्य अस्ति गद्यस्य यथा पठनं तथा पद्यमपि केचन शिक्षकाः पाठयन्ति, पद्यमपि गद्यरूपेण पाठयन्ति, तद् न अनुगुणं। गद्यपद्येषु गति अनुगुणं भाषणं, पद्यं पद्यरूपेण पाठनीयं, गद्यं गद्यरूपेण पाठनीयम्, एतदपि ध्यानं भवेत्। रसानुगुणं भाषणम्, आरोह अवरोह क्रमसम्पादनं, रस अनुगुणमपि पाठनीयम्, इदं नास्ति यद् यथा कथञ्चित् पाठनीयं, रस अनुगुणमपि भाषणं करणीयमेव। अतः प्रारम्भिकसमये छात्रेभ्यः उच्चारणशिक्षणं सम्यक् रूपेण दातव्यं। परवर्तिसमये अस्ति सम्भाषणस्य अभ्यासः, सम्यक् रूपेण भाषणं सम्भाषणमेव। सम्भाषणम् इत्युक्ते सम्यक् रूपेण भाषणं सम्भाषणं भवति। सम्भाषणस्य विकासार्थं वयं किं कर्तुं शक्नुमः, प्रारम्भिकसमये तु शब्दानां विषये ज्ञातवान् एव, उच्चारणं कथं करणीयं, महाप्राण उच्चारणशिक्षणे तत्सर्वं ज्ञातवान् सामान्यरूपेण। वर्णानाम् उच्चारणं कथं भवेत्, शब्दानाम् उच्चारणं कथं भवेत्, अल्पप्राण महाप्राणयोः मध्ये प्रभेदः इत्यादि विषये यदा सः अवगच्छति, परवर्तिसमये किं भवति, सम्भाषणे शुद्ध उच्चारणं नित्यन्तम् आवश्यकम्। एतत् अत्यन्तम् आवश्यकं किम् अस्ति, सम्भाषणे शुद्ध उच्चारणम् आवश्यकम् अस्ति। अल्पप्राण शब्दानां प्रभेदः यदा सः अवगच्छति, वर्णयोः मध्ये प्रभेदः यदा सः अवगच्छति, अनन्तरं सः किं करोति, सम्भाषणस्य आरम्भं करोति। सम्भाषणसमये अस्माकं किं सर्वदा ध्यानं भवेत्, शुद्ध उच्चारणं नित्यन्तम् आवश्यकं भवति एव। सम्भाषणस्य अभ्यासनिमित्तमपि भागद्वयं भवति, एकम् अस्ति व्याकरण आधारितं संरचना, सान्दर्भिकसंरचना। व्याकरण आधारित इत्युक्ते व्याकरणसम्पर्के ये केऽपि अंशाः सन्ति तत्र यथा तस्य अशुद्धता न भविष्यति तस्मिन् क्षेत्रे ध्यानं दातव्यम्। अत्र वदति व्याकरण आधारितसंरचना इत्युक्ते शब्दरूप धातुरूप आदीनां सुप्रयोगः, शब्दरूप धातुरूप इत्यादीनां यथा सम्यक् प्रयोगः। यथा वयं किं कुर्मः, सामान्यरूपेण यदा संस्कृतस्य सम्भाषणम् आरम्भः भवति तस्मिन् स्थाने धातुरूपाणां सर्वेषां धातुरूपाणां सम्यक् रूपेण प्रयोगः न भवति। तत्र अतीतकाले तवत् प्रत्ययस्य प्रयोगः भवति, अथवा समाप्रयोगः भवति, अथवा नाम तत्र पञ्चमविभक्तिस्थाने वयं तसिल् प्रत्ययस्य प्रयोगं कुर्मः। अतः एतत्तु सम्यक् अस्ति, तथापि शब्दरूप धातुरूप आदीनां सुप्रयोगः यथा भविष्यति तत्रापि ध्यानम् अस्माकं भवेत्। अतः तत्र एकमपि वाक्यमपि तैत्तिरीयोपनिषदात् अपि प्रसिद्धं भवति, एकः शब्दः सुप्रयुक्तः सम्यक् ज्ञानस्वर्गलोके च कामदुग्धः भवति। एतद् वाक्यं प्रसिद्धं भवति। एकं शब्दं यदि वयं सम्यक् रूपेण प्रयोगं कुर्मः, तस्य शब्दस्य यदि सम्यक् रूपेण ज्ञानं भवति तर्हि स्वर्गलोके अस्माकं किं भवति, स्वर्गलोकं प्राप्तं भवति। इत्युक्ते अमरकोशं यदि भवन्तः पश्यन्ति तत्र एकस्य शब्दस्य बहवः प्रतिशब्दाः सन्ति।
अतः किं भवति एकः शब्दः सुप्रयुक्तः सम्यक् ज्ञातः स्वर्गलोककामदुग्धः भवति एव। तथैव अत्रापि तैत्तिरीयोपनिषदि एकस्मिन् प्रसङ्गे अपि उल्लिखितः अस्ति शिक्षावल्लीप्रकरणे शिक्षां व्याख्यास्यामः वर्णः स्वरः क्षणमेकं शिक्षां व्याख्यास्यामः वर्णः स्वरः मात्राबलं क्षाम सन्तान इत्यपि वाक्यमपि प्रसिद्धं भवति एव। परवर्ती समये बिन्दुद्वयमासीत् सान्दर्भिकसंरचना इत्युक्ते एकं श्लोकं प्रसिद्धं भवति व्याघ्र्यथा हरेत् पुत्रान् द्रष्टाभ्यां न च पीडयेत् भीतापतनभेदाभ्यां तद्वद्वर्णानां प्रयोजयेत्। अर्थात् पाणिनीयशिक्षामध्ये उल्लिखितः अस्ति व्याघ्रीं भवन्ति यदि पश्यन्ति तर्हि सः किं करोति स्वपुत्रान् द्रष्टाभ्याम् इत्युक्ते दन्तानां मध्ये स्थित्वा नयति संस्थाप्य नयति किन्तु तत्र कष्टमपि न भवति। तथैव अस्माकमपि वर्णानां प्रयोजनं व्यवहारमपि तथैव भवेत् यथा अशुद्धतां तत्र न भवेत् इति। भाषणकौशलस्य विकास नाम प्रसङ्गत्रयमासीत्। प्रारम्भिकसमये उच्चारणं, परवर्तिसमये प्रारम्भिकसमये अस्माकं किम् आसीत् उच्चारणं, परवर्तिसमये सम्भाषणाभ्यासः, तृतीयमासीत् भाषणकौशलस्य विकासः इति। बिन्दुत्रयमासीत् खलु। प्रारम्भिकसमये किम् अस्ति उच्चारणशिक्षा दातव्या, उच्चारणशिक्षणात् परं किं भवति सम्भाषणं, परवर्तिसमये भाषणदक्षता इति भवति। अतः भाषणदक्षता कथं विकासं कर्तुं शक्नुमः छात्राणां तदिदानीं परवर्तिबिन्दुः भवति एव। किं वदति न स्वविद्यालये छात्राणां संस्कृतसम्भाषणस्य विकासार्थं वयं सम्भाषणशिबिरस्य आयोजनं कर्तुं शक्नुमः। सम्भाषणशिबिरस्य आयोजनद्वारा किं भवति मौलिक अभिव्यक्तिविकासं छात्राणां भवति। विद्यालये वयं किं कर्तुं शक्नुमः सम्भाषणशिबिराणाम् आयोजनं कर्तुं शक्नुमः। तेन छात्राणां मौलिक अभिव्यक्तिविकासं भवितुम् अर्हति। तत्र एकं प्रसङ्गः अपि भवति चाणक्यस्य एकं वाक्यं। चाणक्यस्य वाक्यं किम् अस्ति विद्या प्रमाणं मुखं भाषणं च। यदि एकस्य जनस्य मुखे यदि भाषणं अस्ति तर्हि सः विद्वान् इति कथं ज्ञातुं शक्नोति यदि तस्य मुखे भाषणम् अस्ति। अतः चाणक्यस्य एतद् वाक्यं दृष्ट्वा इदानीमपि साक्षात्कारपरीक्षा प्रचलति एव। साम्प्रतिकयुगे संस्कृतस्य श्रवण अभावः भवति। अतः यदि भाषणे वयं ध्यानं दद्मः चेत् भाषणविकासः सम्भवति। भाषाविकासः कथं सम्भवति इत्युक्ते साम्प्रतिके वर्तमानसमये संस्कृतस्य श्रवणाभ्यासः दुर्लभः भवति एव। दूरदर्शनेषु एव प्रातःकाले आगच्छति संस्कृतेन नाम वार्ता इति, अनन्तरमेव संस्कृतस्य किं श्रवण अभावः अस्ति। अतः यदि अधिकाधिकं वयं भाषणस्य विकासं कर्तुम् इच्छामः अतः अधिकाधिकशिक्षकस्य दायित्वं भवति संस्कृतेन एव भाषयते। यदि संस्कृतेन एव भाषणं करोति चेत् तेन किं भवति छात्राणां भाषणकौशलस्य विकासं भवितुम् अर्हति एव। यदा कदापि वयं छात्राणां किं कर्तुं शक्नुमः भाषणकौशलस्य विकासं कर्तुम् इच्छामः तस्मिन् समये केषुचित् विषयेषु अस्माकं ध्यानं दातव्यं। मानसिकभारसाम्यं यथा सुरक्षा भवेत् तदर्थं किं कर्तुं शक्नुमः नाम छात्राणां मानसिकविकाससुरक्षानिमित्तं पुराण इत्यादि विषयान् वक्तुं तत्र शक्नुमः। तेन छात्राः किं भवन्ति तेषां मानसिकभारसाम्यं सम्यक् भवति। पुराणादिविषये या उपलब्धनीतिशिक्षा अस्ति तां कथा इत्यादिकं वक्तुं शक्नुमः। परवर्ती समये वदति ध्वनितत्त्वसम्बन्धीय इत्युक्ते स्वरवर्णानां व्यञ्जनवर्णानां च स्पष्टतया भाषणं। शिक्षकस्य एतत् ध्यानं भवेत् तत्र यथा सः सम्यक् रूपेण वदिष्यति छात्रः तदर्थं स्वरवर्णानां व्यञ्जनवर्णानां यथा स्पष्टतया भाषणं तदपि तस्य प्रमुखं दायित्वं भवेत्। अल्पप्राणमहाप्राणयोः मध्ये प्रभेदं प्रदर्श्य भाषणं करणीयं। गद्यपद्यमध्ये गत्यानुगुणं भाषणं करणीयं। रसानुगुणं भाषणं आरोह अवरोह इत्यादि मध्ये अपि ध्यानं दातव्यम्। अनेन किं भवति अस्माकं भाषणमपि सम्यक् रूपेण प्रचलति एव। यदि छात्रस्य भाषणदक्षता विकासार्थं वयं सभा प्रतियोगिता इत्यादिं कृत्वा अपि तस्य भय इत्यादिकमपि दूरं कर्तुं शक्नुमः। छात्रस्य भाषणक्षेत्रे या दुर्बलता तां दुर्बलतां दूरीकर्तुं वयं सभा अथवा प्रतियोगितासु तस्मै वदामः भवान् भागं ग्रहणं करोतु तेन अपि तस्य समस्या समाधानं भवितुम् अर्हति। अत्र किं वदति स्वरव्यञ्जनवर्णानां स्पष्टतया भाषणं यदि कुर्मः तेन भाषणदक्षता विकासं भवितुम् अर्हति। सामान्यरूपेण वदामि अल्पप्राणमहाप्राणमध्ये प्रभेदं दृष्ट्वा भाषणं कुर्मः चेत् तेन अपि छात्रस्य भाषणदक्षता विकासं भवितुम् अर्हति। गद्यपद्यो मध्ये यत् गतिः अस्ति इत्युक्ते पद्यं पद्यरूपेण पाठनीयं स्वरमाध्यमेन गद्यं गद्यरूपेण पाठनीयं यत्रापि अस्माकं ध्यानं भवति चेत् उत्तमं भवति। रसानुगुणं भाषणम् अर्थात् आरोह अवरोह अत्रापि क्रमानुसारं पाठनीयं चेत् तेनापि छात्रस्य लाभः भवति। छात्रः भाषणं कर्तुं शक्नोति। भाव अनुगुणं समुचिततया भाषणम् उपयोजनं
भावं यथा अस्माकं प्रकटनं भवति तथैव भाषा अपि भवेत्। भावः लघु अस्ति, तत्र भाषा यदि कठिना भवति चेत् भावः अपि ग्रहणकष्टदायकं भवति। भावः इत्युक्ते भावना भवति। भावना मम भावना यथा अस्ति तां भावनाम् अहं प्रकटयितुम् अत्र इच्छामि, किन्तु मम भाषा यदि कठिना भवति तर्हि तेन मम लाभः नास्ति। अतः भाषा अपि सरला भवेत्, तेन सर्वेषां लाभः भवति। पर्याप्तकण्ठस्वरेण भाषणसम्पादनम् इत्युक्ते अहम् एकस्यां सभां प्रति गतवान्, तत्र अहं लघुस्वरेण उक्तवान्, सम्यक् रूपेण न उक्तवान्, येन कारणेन किम् अभवत् एव मम भाषणं सम्यक्तया न अभवत् एव। अतः पर्याप्तकण्ठस्वरेण उच्चस्वरेण वक्तव्यमेव, यत्रापि अस्माकं ध्यानं भवेत्। शत्रूणां यथा भावः आगतः भवति तथा भाषणदाने प्रेरणाप्रदानं। यथा श्रोतारः इच्छन्ति तथैव अस्माकं सर्वदा भाषणं भवेत् एव, अत्रापि ध्यानं भवेत्। विराम अर्धविराम इत्यादिषु अपि अस्माकं ध्यानं भवेत्। विराम कुत्र नेतव्य, अर्धविराम कुत्र नेतव्य, कुत्रचित् किञ्चित् क्षणं स्थित्वा वक्तव्यम्, एतेषु विषयेषु अपि अस्माकं ध्यानं भवेत् एव। एतानि कार्याणि यदि कुर्मः चेत् छात्रस्य भाषणदक्षता विकासः भवितुम् अर्हति एव। सम्प्रति कौशलसम्पर्कीय केचन प्रश्नाः सन्ति, तान् प्रश्नान्तरं नाम स्थापयामि। भाषणकौशलसम्पर्कीय किं वर्णस्य उच्चारणस्थानं न भवति। भाषणकौशले प्रश्नः अस्ति कण्ठः, दन्तः, तालु, पादः। सम्यक् विकल्पः अत्र भवति पादः इति, यतोहि पादतः एव किमपि न आगच्छति। अकुविसर्जनीयानां कण्ठ, परिवर्तितम् इचुयसानां तालु, ऋटुरसाणां दन्त इति भवति। अतः सम्यक् विकल्पः अत्र किं भवति, पादः इति भवति। पादतः एव वर्णस्य उच्चारणं न भवति एव। वर्णप्रकरणे इति सम्पर्के स्वतन्त्र वीडियो अस्ति, गत्वा द्रष्टुम् अर्हन्ति एव। मनुष्यस्य वाणी यदा प्रकटिता भवति सा भवति परा, पश्यन्ति, वैखरी, मध्यमा। सम्यक् विकल्पः अत्र किं भवति, मनुष्यस्य यदा वाणी प्रकटनं भवति तदा सा भवति वैखरी इति। अतः सम्यक् विकल्पः वैखरी। 2018 वर्षे प्रश्नः आसीत् मित्राणि। एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं नाम नैकेषु विषयेषु चर्चां कृतवन्तः। मुख्यतः भाषणकौशलस्य विकासार्थं चर्चां कृतवन्तः। अग्रिमसत्रे पठनकौशले चर्चां कुर्मः। तावत्पर्यन्तं विरमामि मित्राणि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, शुभरात्रि, पुनः मिलामः।